एमने पर विनंती करूं छूं सविताबेन अहीं आओ जरा कुर्सी पर। अरे बाहुभाई बंने जना दरेक दीकरीनु तिलक करी एमनु स्वागत करशे। एक मारी दीकरीओने विनंती के तमारू तिलक थाय, तमारू तिलक थाय सांभळजो त्यारे तमारा कपाळमां अने अंगूठा उपर तिलक करवामां आवशे। तमने तमारा चरण स्पर्श करशे, तमने नमन करशे। तमारे एमने नमन करवाना नथी, आ खास सूचना। तमने नमशे, तमारे एमने नमवानुं नथी, नहीतर सार्थक थाय नहीं। आ एनी सिस्टम छे। એટલે દરેક દીકરીને સન્માન ભેર એનું તિલક કરવાનું છે, એનું સ્વાગત કરી અને ભેટ આપવામાં આવશે। પેલા આ સવિતાબેન અહીં આવો ભાઈ। आवाज लाइव शिवाय सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मता। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता। नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते जगदम्बिकाय नमो नमः। गंधपुष्पमक्षतान् समर्पयामि च नमस्करोमि। अथ कुमारिकानां पूजयेत। ये दीकरीओने तिलक करो अक्षत पार्वती की दो। नमस्तस्यै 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 नमो नमः। अथ कुमारिकां पूजयेत। ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति न सारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रखदस्वामरुतः कृष्णेन्मातर शुभं जावानो विदधेवो जगमयः अग्निशिवा मानवः सूरचक्षसो। तिलक करो। प्रखदस्वामरुतः कृष्णेन्मातर शुभं जावानो विदधे जगमयः अग्निशिवा मानवः सूरचक्षसो विश्वेनो देव अवसा गमन्निः। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येर्माक्षत्राः स्थिरैरन्ते सुस्तवागुप्ससनो विर्वसे बहितन् जदायुः शतमिन्दुशरदो अन्तिदेवा जदरा जगरा जरसन्तनो नाम पुतरासो जद्रपितरो भवन्ति मानो
मध्यारे ऋभर्ता युगन्धोः अदितिद्यो अदितिः अन्तरिक्षमदितिः माता सपिता सपुत्रः विश्वे देवाः अदितिः जातम् अदिर्निजनित्वम् द्योः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोहृदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगो शान्तिरेव शान्ति क्षमा शान्तिरेर्देः जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः वसुभ्यः स्वस्ति श्रिया विनाशकिया धर्मकल्याणवृद्धिदा विनायकं प्रयानिधिया ताञ्जस्वस्ति प्रबन्धुना नारदाद्या ऋषिर्गणाः येचान्ये शतपोदना भवन्तो यजमानस्य आशीर्वाद परायण मंत्रार्थमा सफला सन्तु पूर्ण मनोरथा शत्रुना बुद्धिनाशस्तु मित्राणामुदयस्तव यावद् भूमण्डलं तदीये सशैलमनकामनो तावन्निश्चन्द्रवेदिन्या सन्दति पुत्रपौत्रकी देहान्ते परमहंसानो यस्सूरे दुर्लभे प्राप्नोति पुरुषो निर्यौ महामाया प्रसादत लभते परमं रूपं शिवेना समोदते एतद् कर्म प्रधानजलदाब्धुनो गन्धपुष्पमुक्षता समर्पयामि अथ त्रिगुणात्मिकानं ध्यायेत यासुरे स्वयं श्रीकृष्णं भवने स्वलक्ष्मी पापात्मदाच्यतधिया हृदये सुबुद्धि श्रद्धा सतां कुलजना प्रवमास्य लज्जा ताण्डवानता स्म परिपा लयते विषवं किं वर्णया समरूपमजेन्दवेद किं चार्देवीर्यमसुर क्षयकारिभूरे किं चार्देशुचरिता निवदत् भूतानि सर्वेषु देवसुरदे भगना दिगेषु हेतु समस्त जगदा त्रिगुणार्पिदोषणे न गयाम्यसे हरिहरा दिव्याप्यपारा सर्वाश्रयान्तिलमिदं जगदंसभूता मव्याकृता हि परमा प्रकृते स्वमधेया या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता
संस्थिता नमस्तस्यै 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 नमो नमः। एतद् कर्म प्रधान देवी कुमारिका कन्यायां नमो नमः। गन्धं पुष्पम् अक्षतान् प्रार्थनापूर्वकेन अनन्तकोटि नमस्कारान् समर्पयामि च नमस्करोमि। दरेक कन्या तिलक થઈ જાય પછી અમે આગળ આવી દરેક કન્યાને વંદન કરવાના છે તમારે ત્રણેય જણાને। આગળ આવી જાઓ અને વંદન કરો। આવો પહેલા જઈને વંદન કરવાના। આ કુમારિકાઓને પ્રાર્થના કરવાની છે કે કુમારિકાઓ જે નવદુર્ગાનું સ્વરૂપ છે, જગદંબાનું સ્વરૂપ કહેવાય, તે ત્રિગુણાત્મિકા શક્તિને વંદન કરી પ્રાર્થના કરવાની છે। જે કામનાઓ છે એને એ કામનાઓ મારી પાસે પૂર્ણ કરવા વાળા બનજો। આ મંડળ ફૂલે અને ફાલે ને એમાં એવા તું આશીર્વાદ આપવા વાળી બનજે। એ પાસે આવો એ ત્રિગુણાત્મિકા શક્તિને વંદન કરવાનો ભાવ। विद्योदाम समप्रभा मृगपदे स्कंदस्थितां भीषणां कन्या भी करवा लखेट विदधर बस्ता